अथ सप्तमोऽध्यायः। शौनक उवाच निर्गते नारदे सूत भगवान् बादरायणः श्रुतवांस्तदभिप्रेतम् ततः किमकरोद्विभुः। सूत उवाच ब्रह्मनद्याम् सरस्वत्याम् आश्रमः पश्चिमे तटे शम्याप्रास इति प्रोक्तः ऋषीणाम् सत्रवर्धनः। तस्मिन् स्वाश्रमे व्यासो बदरीषण्डमण्डिते आसीनोप उपस्पृश्य प्रणिदध्यौ मनस्वयम्। भक्तियोगेन मनसि सम्यक् प्रणिहिते मले अपश्यत् पुरुषम् पूर्वम् मायाम् च तदपाश्रयाम्। यया सम्मोहितो जीवः आत्मानम् त्रिगुणात्मकम् परोऽपि मनुतेनर्थम् तत्कृतम् चाभिपद्यते। अनर्थोपशमम् साक्षात् भक्तियोगम् अधोक्षजे लोकस्याजानतो विद्वान् चक्रे सात्वतसंहिताम्। यस्याम् वै श्रूयमाणायाम् कृष्णे परमपूरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापहा। स संहिताम् भागवतीम् कृत्वानुक्रम्य चात्मजम् शुकम् अध्यापयामास निवृत्तिनिरतम् मुनिः। शौनक उवाच स वै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहतीम् एताम् आत्मारामः समभ्यसत्। सूत उवाच आत्मारामाश्च मुनयो निर्ग्रन्थाप्युरुक्रमे कुर्वन्त्यहैतुकीम् भक्तिम् इत्थम् भूतगुणो हरिः। हरेर्गुणाक्षिप्तमतिः भगवान् बादरायणिः अध्यगान् महदाख्यानम् नित्यम् विष्णुजनप्रियः। परीक्षितोऽथ राजर्षेः जन्मकर्म विलापनम् संस्थाम् च पाण्डुपुत्राणाम् वक्षे कृष्णकतोदयम्। यदा मृधे कौरवसृञ्जयानाम् वीरेष्वथो वीरगतिम् गतेषु वृकोदराविद्यगदाभिमर्श भग्नोरुदण्डे धृतराष्ट्रपुत्रे। भर्तुः प्रियम् द्रौणिरिति स्म पश्यन् कृष्णासुतानाम् स्वपताम् शिरांसि उपाहरत् विप्रियमेव तस्य जुगुप्सितम् कर्म विगर्हयन्ती। माता शिशूनाम् निधनम् सुतानाम् निशम्य घोरम् परितप्यमाना तदा रुदत् बाष्पकलाकुलाक्षी ताम् सान्त्वयन्नाह किरीटमाली। तदा शुचस्ते प्रमृजामि भद्रे यद्ब्रह्मबन्धोः शिराततायिनः गाण्डीवमुक्तैः विशिखैरुपाहरे त्वाक्रम्य यत्स्नास्यसि दग्धपुत्रा। इति प्रियाम् वल्गुविचित्रजल्पैः स सान्त्वयित्वा अच्युतमित्रसूतः। अन्वाद्रवत् दंशित उग्रदन्वा कपिध्वजो गुरुपुत्रम् रथेन तमापतन्तम् स विलक्ष्य दूरात् कुमारहोद्विग्नमना रथेन पराद्रवत् प्राणपरीप्सुरुर्व्याम् यावद्गमम् रुद्रभयात् यतार्कः। यदा शरणमात्मानम् ऐक्षतः शान्तवाजिनम् अस्त्रम् ब्रह्मशिरोमेने आत्मत्राणम् द्विजात्मजः। अथोपस्पृश्य सलिलम् सन्धदे तत्समाहितः अजानन् उपसंहारम् प्राणकृच्छ्र उपस्थिते। ततः प्रादुष्कृतम् तेजः प्रचण्डम् सर्वतो दिशम् प्राणापदम् अभिप्रेक्ष्य विष्णुम् जिष्णुरुवाचः। अर्जुन उवाच कृष्ण कृष्ण महाबाहो भक्तानाम् अभयङ्करा त्वमेको दह्यमानानाम् अपवर्गोऽसि संसृतेः। त्वमाद्यः पुरुषः साक्षात् ईश्वरः प्रकृतेः परः मायाम् युधस्य चित्शक्त्या
कैवल्ये स्थितात्मनि स एव जीवलोकस्य मायामोहितचेतसः विधत्से स्वेन वीर्येण श्रेयो धर्माधिलक्षणम् तथायं चावतारस्ते भुवो भारजिहीर्षया स्वानां चानन्यभावानाम् अनुध्यानाय चासकृत् किमिदं स्वित्कुतो वेति देवदेवा न वेद्म्यहं सर्वतोमुखं मायाति तेजः परमदारुणम् श्रीभगवानुवाच वेत्तेदं द्रोणपुत्रस्य ब्राह्मम् अस्त्रं प्रदर्शितं नैवासौ वेदसंहारं प्राणबाध उपस्थिते न ह्यस्यान्यतमं किञ्चित् अस्त्रं प्रत्यवकर्षणं जह्यस्त्रतेज उन्नद्धम् अस्त्रज्ञो ह्यस्त्रतेजसा सूत उवाच श्रुत्वा भगवता प्रोक्तं फाल्गुनः परवीरः स्पृष्ट्वापस्तं परिक्रम्य ब्राह्मं ब्राह्माय सन्धदे संहत्यान्योन्यम् उभयोः तेजसी शरसंवृते आवृत्य रोदसीखं च ववृधातेऽर्कवन्निवत् दृष्ट्वास्त्रतेजस्तु तयोः त्रीन् लोकान् प्रदहन्महत् दह्यमानाः प्रजाः सर्वाः सांवर्तकम् अमंसत प्रजोपप्लवम् आलक्ष्य लोकव्यतिकरं च तम् मतं च वासुदेवस्य सञ्जहारार्जुनोद्वयम् तथा आसाद्य तरसा दारुणं गौतमीसुतम् बबन्दामर्षतां राक्षः पशुं रशनयायता शिबिराय निनीशन्तं दाम्ना बद्ध्वा रिपुं बलात् प्राहार्जुनं प्रकुपितो भगवान्नम्बुजे क्षणः मैनं पार्तार्हसि त्रातुं ब्रह्मबन्धुमिमं जहि योऽसौ अनागसः सुप्तान् अवधीन् निशिबालकान् मत्तं प्रमत्तम् उन्मत्तं सुप्तं बालं स्त्रियं जडं प्रपन्नं विरथं भीतं न रिपुं हन्ति धर्मवित् स्वप्राणान् यः परप्राणैः प्रपुष्णात्यग्रणः कलः तद्वदस्तस्य हि श्रेयो यद्दोषाद्यात्यदः पुमान् प्रतिश्रुतं च भवता पाञ्चाल्यै शृण्वतो मम आहरिष्ये शिरस्तस्य यस्ते मानिनि पुत्रः तदसौ वद्यतां पाप आतताय्यात्मबन्धुः भर्तुश्च विप्रियं वीर कृतवान् कुलपांसनः एवं परीक्षता धर्मं पार्थः कृष्णेन चोदितः नैच्छद्हन्तुं गुरुसुतं यद्यप्यात्महनं महान् अथोपेत्य स्वशिबिरं गोविन्दप्रियसारथिः न्यवेदयत्तं प्रियायै शोचन्त्यात्मजान् हतान् तथा हृतं पशुवत्पाशबद्धम् अवाङ्मुखं कर्म जुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरोस्तुतं वामस्वभावा कृपया ननाम च उवाच चासहन्त्यस्य बन्धनानयनं सति मुच्यताम् एष ब्राह्मणो नितरां गुरुः स रहस्यो धनुर्वेदः स विसर्गोपसंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोर्धं पत्न्यास्ते नान्वगात् वीरसूकृपी तद्धर्मज्ञ महाभाग भवद्भिः गौरवं कुलं वृजिनं नार्हति प्राप्तुं पूज्यं वन्द्यम् अभीक्ष्णशः मारोदीरस्य जननी गौतमी पतिदेवता यताहं मृतवत्सार्ता रोदिम्यश्रुमुखी मुहुः यैः कोपितं ब्रह्मकुलं राजन्यैरजितात्मभिः तत्कुलं प्रदहत्याशु सानुबन्धं शुचार्पितम् सूत उवाच
धर्म्यं न्याय्यं सकरुणं निर्व्यलीकं समं महत् राजा धर्मसुतो राज्ञाः प्रत्यनन्दद्वचो द्विजाः नकुलः सहदेवश्च युयुधानो धनञ्जयः भगवान् देवकीपुत्रो ये चान्येयाश्च योषितः तत्राहमर्षितो भीमः तस्य श्रेयान्वधः स्मृतः न भर्तुः नात्मनश्चार्ते योहन् सुप्तान् शिशून् वृथा निशम्य भीमगदितं द्रौपद्याश्च चतुर्भुजः आलोक्य वदनं सख्युः इदमाह हसन्निव श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्यः आततायी वधार्हणः मयैवोभयमाम्नातं परिपाह्यनुशासनम् कुरु प्रतिश्रुतं सत्यं यत्तत्सान्त्वयता प्रियाम् प्रियं च भीमसेनस्य पाञ्चाल्या मह्यमेव च सूत उवाच अर्जुनः सहसाज्ञाय हरेर्हार्दमतासिना मणिं जहार मूर्धन्यं द्विजस्य सह मूर्धजम् विमुच्य रशनाबद्धं बालहत्याहतप्रभं तेजसा मणिनाहीनं शिबिरान्निरयापयत् वपनं द्रविणादानं तानान्निर्यापणं तथा एष हि ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिकः पुत्रशोकातुराः सर्वे पाण्डवाः सह कृष्णया स्वानां मृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे सप्तमोऽध्यायः श्रीहरये नमः। अथाष्टमोऽध्यायः सूत उवाच अथ ते सम्परेतानां स्वानामुदकमिच्छतां दातुं स कृष्णा गङ्गायां पुरस्कृत्ययुस्त्रियः ते निनीयोदकं सर्वे विलप्य च भृशं पुनः आप्लुता हरिपादाब्ज रजः पूतसरिज्जले तत्रासीनं कुरुपतिं धृतराष्ट्रं सहानुजं गान्धारीं पुत्रशोकार्तां पृथां कृष्णां च माधवः सान्त्वयामास मुनिभिः हतबन्धून् शुशार्पितान् भूतेषु कालस्य गतिं दर्शयन्न प्रतिक्रियां साधयित्वा जातशत्रोः स्वं राज्यं कितवैर्हृतं घातयित्वा सतो राज्ञः कचस्पर्शक्षतायुषः याजयित्वाश्वमेधैस्तं त्रिभिरुत्तमकल्पकैः तद्यशः पावनं दिक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च शैनेयोद्धवसंयुतः द्वैपायनादिभिर्विप्रैः पूजितैः प्रतिपूजितः गन्तुं कृतमतिर्ब्रह्मन् द्वारकां व्रतमास्थितः उपलेभेऽभिधावन्तीम् उत्तरां भयविह्वलाम् उत्तर उवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वदभयं पश्ये यत्र मृत्युः परस्परम् अभिद्रवति मामीश शरस्तप्तायसो विभो कामं दहतु मां नाथ मामे गर्भो निपात्यताम् सूत उवाच उपधार्य वचस्तस्याः भगवान् भक्तवत्सलः अपाण्डवमिदं कर्तुं द्रौणेरस्त्रमबुध्यत तर्ह्येवाथ मुनिश्रेष्ठ पाण्डवाः पञ्चसायकान् आत्मनोऽभिमुखान् दीप्तान् नालक्ष्यास्त्राण्युपाददुः व्यसनं वीक्ष्य तत्तेषाम् अनन्यविषयात्मनाम् सुदर्शनेन स्वास्त्रेण स्वानां रक्षां व्यदाद्विभुः अन्तस्तः सर्वभूतानाम् आत्मा योगेश्वरो हरिः स्वमायया वृणोद्गर्भं वैराट्याः कुरुतन्तवे यद्यप्यस्त्रं ब्रह्मशिरस्तु अमोघं चाप्रतिक्रियं वैष्णवं तेजासाद्य
समशाम्यद्भृगूद्वः मामंस्ताह्येतदाश्चर्यम् सर्वाश्चर्यमयेच्युते य इदम् मायया देव्या सृजत्यवतिहन्त्यजः ब्रह्मतेजो विनिर्मुक्तैः आत्मजैः सह कृष्णया प्रयाणाभिमुखम् कृष्णम् इदमाह पृथा सती कुन्त्युवाच नमस्ते पुरुषम् त्वाद्यम् ईश्वरम् प्रकृतेः परम् अलक्ष्यम् सर्वभूतानाम् अन्तर्बहिरवस्थितम् मायाजवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यता तथा परमहंसानाम् मुनीनाम् अमलात्मनाम् भक्तियोगविधानार्थम् कथम् पश्येम हि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये यथा हृषीकेशकलेन देवकी कंसेन रुद्धातिशिरम् शुशार्पिता विमोचिताहम् च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विशान्महाग्नेः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारतास्त्रतो द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः विपदः सन्तु नः शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनम् यत्स्यात् अपुनर्भवदर्शनम् जन्मैश्वर्यश्रुतश्रीभिः एधमानमदः पुमान् नैवार्हत्यभिदातुम् वै त्वाम् अकिञ्चन गोचरम् नमो अकिञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः मन्ये त्वाम् कालमीशानम् अनादिनिधनम् विभुम् समम् चरन्तम् सर्वत्र भूतानाम् यन्मितः कलिः न वेद कश्चित् भगवंश्चिकीर्षितम् तवेहमानस्य नृणाम् विडम्बनम् न यस्य कश्चित् दयितोऽस्ति कर्हिचित् द्वेष्यश्च यस्मिन् विषमामतिर्नृणाम् जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तिर्यङ्नृशिशु यादस्सु तदत्यन्तविडम्बनम् गोप्या ददे त्वयि कृतागसि दाम तावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रम् निनीय भयभावनया स्थितस्य सा माम् विमोहयति भीरपि यद्भिभेति केचिदाहुरजम् जातम् पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्ववाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्याम् याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषाम् भारावतारणायान्ये भुवो नावैवो ददौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्तितः भवेस्मिन् क्लिश्यमानानाम् अविद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृणन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितम् जनाः त एव पश्यन्त्यचिरेण तावकम् भवप्रवाहो परमम् पदाम्बुजम् अप्यद्य नस्त्वम् स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषाम् न चान्यद्भवतः पदाम्बुजात् परायणम् राजसु योजिताम् हसाम् केवयम् नाम रूपाभ्याम् यदुभिः सह पाण्डवाः भवतो अदर्शनम् यर्हि ऋषिकाणामिवेशितुः नेयम् शोभिष्यते तत्र यथेदानीम् गदाधरा
त्वत्पदैरङ्किता भाति त्वलक्षणविलक्षितैः इमे जनपदा स्वृद्धाः सुपक्वौषधिवीरुदः वनाद्रिनद्युदन्वन्तो ह्येदन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्दि दृढं पाण्डुषु वृष्णिषु त्वयि मे अनन्यविषया मतिः मधुपते सकृत् रतिम् उद्वहता दद्धा गङ्गे वौगम् उदन्वति त्वयि मे अनन्यविषया मतिर्मधुपते सकृत् रतिमुद्वहता दद्धा गङ्गे वौगम् उदन्वति श्रीकृष्णा कृष्णसखा वृष्णिऋषभावनिदृग्राजन्यवंशदहनानपवर्गवीर्या गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिल गुरो भगवन्नमस्ते योगेश्वराखिल गुरो भगवन्नमस्ते योगेश्वराखिल गुरो भगवन्नमस्ते सूत उवाच पृतयेत्तम् कलपदैः परिणूताखिलोदयः मन्दम् जहास वैकुण्ठो मोहयन्निव मायया ताम् बाडमित्युपामन्त्र्य प्रविश्य गजसाह्वयम् स्त्रियश्च स्वपुरम् यास्यन् प्रेम्णा राज्ञा निवारितः व्यासाद्यैरीश्वरेहाज्ञैः कृष्णेनाद्भुतकर्मणा प्रबोधितोऽपीतिहासैः नाबुध्यत शुचार्पितः आह राजा धर्मसुतः चिन्तयन् सुहृदाम्बदम् प्राकृतेन आत्मना विप्राः स्नेहमोहवशम् गतः अहो मे पश्यताज्ञानम् हृदि रूढम् दुरात्मनः पारक्यस्यैव देहस्य बह्व्यो मे क्षौहिणीर्हताः बालद्विजसुहृन्मित्र पितृभ्रातृगुरुद्रुहः न मे स्यान्निरयान्मोक्षो ह्यपि वर्षायुतायुतैः नैनो राज्ञः प्रजाभर्तुः धर्मयुद्धे वदोद्विषाम् इति मे न तु बोधाय कल्पते शासनम् वचः स्त्रीणाम् मद्धतबन्धूनाम् द्रोहो योऽसौ हि होत्तितः कर्मभिर्गृहमेदीयैः नाहम् कल्पो व्यपोहितुम् यथा पङ्केन पङ्काम्बः सुरया वा सुराकृतम् भूतहत्याम् तथैवैकाम् न यज्ञैर्मार्ष्टुमर्हति इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे अष्टमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। अथ नवमोऽध्यायः। सूत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवित्सया ततो विनशनम् प्रागात् यत्र देवव्रतोपतत् तदा ते भ्रातरः सर्वे सदश्वैः स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्र व्यासधौम्यादयस्तथा भगवानपि विप्रर्षे रथेन स धनञ्जयः स तैर्व्यरोचत नृपः कुबेरैव गुह्यकैः दृष्ट्वा निपतितम् भूमौ दिवश्च्युतमिवामरम् प्रणेमुः पाण्डवा भीष्मम् सानुगाः सहचक्रिणा तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तमा राजर्षयश्च तत्रासन् द्रष्टुम् भरतपुङ्गवम् पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाजः स शिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमदः त्रितो गृत्समदोसितः कक्षीवान् गौतमोत्रिश्च कौशिकोत सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैरुपेता जग्मुः कश्यपाङ्गिरसादयः तान् समेतान् महाभागान्
उपलभ्य वसूत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास माययोपात्तविग्रहं पाण्डुपुत्रानुपासीनान् प्रश्रय प्रेमसङ्गतान् अभ्याचष्टानुरागाश्रैः अन्धीभूतेन चक्षुषा अहो कष्टम् अहोऽन्याय्यम् यद्यूयम् धर्मनन्दनाः जीवितुम् नार्हत क्लिष्टम् विप्रधर्माच्युताश्रयाः संस्थिते अतिरते पाण्डौ पृता बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती मुहुः सर्वं कालकृतं मन्ये भवतां च यदप्रियम् सपालो यद्वशे लोको वायोरिव गणावलिः यत्र धर्मसुतो राजा कदा पाणिर्वृकोदरः कृष्णोऽस्त्री गाण्डिवं चापं सुहृत्कृष्णस्ततो विपत् न ह्यस्य कर्हिचिद्राजन् पुमान् वेद विधित्सितम् यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि हि तस्मादिदं दैवतन्त्रम् व्यवस्य भरतर्षभा तस्यानुविहितो नाथ पाहि प्रजाः प्रभो एष वै भगवान् साक्षात् आद्यो नारायणः पुमान् मोहयन् मायया लोकम् गूढः चरति वृष्णिषु अस्यानुभावम् भगवान् वेदगुह्यतमम् शिवः देवर्षिः नारदः साक्षात् भगवान् कपिलो नृप यम् मन्यसे मातुलेयम् प्रियम् मित्रम् सुहृत्तमम् अकरोः सचिवम् दूतम् सौहृदादत सारथिम् सर्वात्मनः समदृशो ह्यद्वयस्यानहङ्कृतेः तत्कृतम् अतिवैषम्यम् निरवद्यस्य न क्वचित् तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितम् यन्मे सूंस्त्यजतः साक्षात् कृष्णो दर्शनमागतः भक्त्या वेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः स देवदेवो भगवान् प्रतीक्षताम् कलेवरं यावदिदं हिनोम्यहम् प्रसन्नः सारुणलोचनोल्लसत् मुकाम्बुजो ध्यानपतश्चतुर्भुजः सूत उवाच युधिष्ठिरस्तदाकर्ण्य शयानं शरपञ्जरे अपृच्छत् विविधान् धर्मान् ऋषीणां चानुशृण्वताम् पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमम् वैराग्यरागोपादिभ्याम् आम्नादो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सहोपायान् यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित् धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्योः वाञ्छितस्तु उत्तरायणः तदोपसंहृत्य गिरः सहस्रणीः विमुक्तसङ्गम् मनादिपूरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते अमीलितदृग्व्यधारयत् विशुद्धया धारणया हताशुभः तदीक्षयैवाशु गतायुधव्यतः निवृत्त सर्वेन्द्रियवृत्तिविभ्रमः तुष्टावजन्यम् विसृजन् जनार्दनम् श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वत पुङ्गवे विभूम्नि
स्वसुखमुपगते क्वचिद्विहर्तुम् प्रकृतिमुपेयुषी यद्भवप्रवाहः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखे रतिरस्तु मे नवद्या युधितुरगरजो विधूम्रविश्वक् कचलुलितश्रमवार्यलङ्कृतास्ये मम निशितशरैः विभिद्यमान त्वचि विलसत्कवचेस्तु कृष्णात्मा सपदि सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथं निवेश्य स्थितवती परसैनिकायुः अक्ष्णाहृतवती पार्थसखे रतिर्ममास्तु व्यवहितपृथनामुखं निरीक्ष्य स्वजनवधाद्विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया यः चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञां धृतमधिकर्तुम् अवप्लुतो रतस्तः धृतरतचरणोऽभ्ययाच्चलद्गुः हरिरिव हन्तुमिभं गतोत्तरीयः शितविशिखहतो विशीर्णदंशः क्षतज परिप्लुत आततायिनो मे प्रसभम् अभिससार मद्वधार्तम् स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्बात्ततोत्रे धृतहयरश्मिनी तच्छ्रिये क्षणीये भगवति रतिरस्तु मे मुमूर्षोः यमिह निरीक्ष्य हतागता स्वरूपम् ललितगतिविलासवल्गुहास प्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुकृतमत्यमुन्मदान्ताः प्रकृतिमगन् किल यस्य गोपवद्वः मुनिगणनृपवर्यसङ्कुले अन्तः सदसि युधिष्ठिरराजसूय येषाम् अर्हणम् उपवेदईक्षणीयो मम दृशिगोचर एषा विरात्मा तमिममहमजम् शरीरभाजाम् हृदि हृदि दिष्टितम् आत्मकल्पितानाम् प्रतिदृशमिव नैकधार्कमेकम् समधिगतोऽस्मि विधूतभेदमोहः सूत उवाच कृष्णे एवं भगवती मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्तश्वास उपारमत् सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्करे सर्वे बभूवुस्ते तूष्णीं वयांसीव दिनात्यये तत्र दुन्दुभयो नेदुः देवमानववादिताः शशंसुः साधवो राज्ञां खात्पेतुः पुष्पवृष्टयः तस्य निर्हरणादीनि सम्परेतस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयम् पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा च अनुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नवमोऽध्यायः। श्रीहरये नमः। अथ दशमोऽध्यायः। शौनक उवाच हत्वा स्वरिक्तस्पृधा ततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः
सहानुजैः प्रत्यवरुद्धभोजनः कथं प्रवृत्तः किमकारशीत्ततः सूत उवाच वंशं कुरोर्वंशदवाग्निनिर्हृतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमना बभूवः निशम्य भीष्मोक्तम् अथाच्युतोक्तम् प्रवृत्तविज्ञानविधूतविभ्रमः शशासगाम् इन्द्र इवाजिताश्रयः परिद्युपान्ताम् अनुजानुवर्तितः कामम् ववर्षपर्जन्यः सर्वकामदुगामही सिशिचुस्म व्रजान् गावः पयसोधस्वतीर्मुदा नद्यः समुद्रागिरयः सवनस्पतिवीरुदः फलन्त्योषधयः सर्वाः काममन्वृतु तस्य वै नाधयो व्याधयः क्लेशा दैवभूतात्महेतवः अजातशत्रौ अभवन् जन्तूनां राज्ञि करिहिचित् उषित्वा हास्तिनपुरे मासान् कतिपयान् हरिः सुहृदां च विशोकाय स्वसुश्च प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञातः परिष्वज्याभिवाद्यतम् आरुरोहरथं कैश्चित् परिष्वक्तोऽभिवादितः सुभद्रा द्रौपदी कुन्ती विराटतनया तथा गान्धारी धृतराष्ट्रश्च युयुत्सुर्गौतमो यमौ वृकोदरश्च धौम्यश्च त्रियो मत्स्यसुतादयः न सेहिरे विमुह्यन्तो विरहं शार्ङ्गधन्वनः सत्सङ्गान्मुक्तदुःसङ्गो हातुं नोत्सहते बुधः कीर्त्यमानं यशो यस्य सकृदाकर्ण्यरोचनम् तस्मिन्यस्तदियः पार्ताः सहेरन् विरहं कथम् दर्शनस्पर्शसंलाप शयनासनभोजनैः सर्वे ते अनिमिषैरक्षैः तमनुद्धृतचेतसः वीक्षन्तः स्नेहसम्बद्धा विचेलुः तत्र तत्रः व्यरुन्धन् उद्गलद्बाष्पम् औत्कण्ठ्याद्देवकीसुते निर्यात्यगारान्नो भद्रम् इति स्याद्बान्धवस्त्रियः मृदङ्गशङ्खभेर्यश्च वीणापणवगोमुखाः दुन्धुर्यानकगण्ठाद्या नेदुर्दुन्दुभयस्तताम् प्रासादशिखरारूढाः कुरुनार्योदिदृक्षया ववृषुः कुसुमैः कृष्णम् प्रेमव्रीडास्मितेक्षणाः सितातपत्रम् जग्राह मुक्तादामविभूषितम् रत्नदण्डम् गुडाकेशः प्रियः प्रियतमस्यः उद्धवः सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाणः कुसुमै रेजे मधुपतिः पति अश्रूयन्ताशिषः सत्याः तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः अन्योन्यमासीत् सञ्जल्प उत्तमश्लोकचेतसाम् कौरवेन्द्रपुरस्त्रीणाम् सर्वश्रुतिमनोहरः स वै किलायम् पुरुषः पुरातनो य एकासीदभिशेषात्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मन्निशि सुप्तशक्तिषु स एव भूयो निजवीर्यचोदिताम् स्वजीवमायाम् प्रकृतिम् सृक्षतीम् अनामरूपात्मनि रूपनामनि विधित्समानो अनुससारशास्त्रकृत् स वायम् यत्पदमत्र सूरयो जितेन्द्रिया निर्जितमातरिश्वनः पश्यन्ति भक्त्युत्कलितामलात्मना नन्वेषसत्त्वम् परिमार्ष्टुमर्हति स वायम् सख्यनुगीतसत्कथो वेदेषु गुह्येषु च गुह्यवादिभिः य एक ईशो जगदात्मलीलया सृजत्यवत्यत्ति न तत्र सज्जते यदा ह्यधर्मेण तमोधियो नृप
जीवन्ति तत्रैष हि सत्त्वतः किल दत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि ददद्युगे युगे अहो अलं श्लाघ्यतमं यदोःकुलम् अहो अलं पुण्यतमं मधोर्वनं यदेष पुंसां वृषभश्रियः पतिः स्वजन्मनाच्रङ्क्रमणेन चाञ्चति अहो बत स्वर्यशसस्तिरस्करी कुशस्थली पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुग्रहेशितम् स्मितावलोकं स्वपतिं स्मयत्प्रजाः नूनं व्रतस्नानहुतादिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति याः सख्यधरामृतं मुहुः व्रजस्त्रियः सम्मुमुहुर्यदाशयाः या वीर्यशुल्केन हृता स्वयंवरे प्रमत्य चैद्यप्रमुखान् हि शुष्मिणः प्रद्युम्न साम्बाम्बसुतादयो परा याश्चाहृता भौमवदे सहस्रशः एताः परं स्त्रीत्वम् अपास्तपेशलम् निरस्तशौचं बत साधु कुर्वते यासां गृहात् पुष्करलोचनः पतिः न जात्वपैत्या हृतिभिर्हृदि स्पृशन् एवं विदागदन्तीनां स गिरः पुरयोषिताम् निरीक्षणेनाभिनन्दन् सस्मितेन ययौ हरिः अजातशत्रुः पृतनां गोपीधाय मधुद्विषः परेभ्यः शङ्कितः स्नेहात् प्रायुङ्क्त चतुरङ्गिणीम् अथ दूरागतान् शौरिः कौरवान् विरहातुरान् सन्निवर्त्य दृढं स्निग्धान् प्रायात् स्वनगरीं प्रियैः कुरुजाङ्गलपाञ्चालान् शूरसेनान् सयामुनान् ब्रह्मावर्तुं कुरुक्षेत्रं मत्स्यान् सारस्वतानथ मरुधन्वमतिक्रम्य सौवीराभीरयोः परान् आनर्तान् भार्गवोपागात् श्रान्तबाहो मनाग्दिबुः तत्र तत्र तत्रत्यैः हरिः प्रत्युद्यतार्हणः सायं भेजे दिशं पश्चात् गविष्टो गां गतस्तदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे दशमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। अथैकादशोऽध्यायः। सूत उवाच आनर्तान् स उपव्रज्य स्वृद्धान् जनपदान् स्वकान् दद्मौ दरवरं तेषां विषादं शमयन्निव स उच्चकाशेदवलोदरोदरोऽपि उरुक्रमस्याधरशोणशोणिमा दाद्मायमानः करकञ्जसम्पुटे यथाब्जषण्डे कलहंस उत्स्वनः तमुपश्रुत्य निनदं जगद्भयभयावहं प्रत्युद्ययुः प्रजाः सर्वा भर्तृदर्शनलालसाः तत्रोपनीतबलयो रवेर्दीपमिवादृताः आत्मारामं पूर्णकामं निजलाभेन नित्यदा प्रीत्युत्पुल्लमुखाः प्रोचुः हर्षगद्गदया गिरा पितरं सर्वसुहृदम् अवितारमिवार्भकाः न तास्मतेनाथ सदाङ्घ्रिपङ्कजम् विरिञ्च वैरिञ्च सुरेन्द्रवन्दितम् परायणं क्षेममिहेच्छतां परं न यत्र कालः प्रभवेत् परः प्रभुः भवायनस्त्वं भव विश्वभावना त्वमेव माता सुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाता भवता स्म यद्वयम् त्रैविष्टपानामपि दूरदर्शनम् प्रेमस्मितस्निग्धनिरीक्षणाननम् पश्येम रूपं तव सर्वसौभगम् यर्ह्यम्बुजाक्षापससारभो भवान् पुरून्मधून्वात सुहृद्दिदृक्षया
तत्राब्दकोटिप्रतिमः क्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युताम् इति चोदीरिता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या वितन्वन् प्राविशत्पुरीम् मधुभोजदशार्हार्ह कुकुरान्धकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव सर्वर्तु सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैः वृतपद्माकरश्रियम् गोपुरद्वारमार्गेषु कृतकौतुकतोरणाम् चित्रध्वजपताकाग्रैः अन्तः प्रतिहतातपाम् सम्मार्जितमहामार्ग रथ्यापणकचत्वराम् सिक्ताम् गन्धजलैरुक्ताम् फलपुष्पाक्षताङ्कुरैः द्वारि द्वारि गृहाणाम् च दध्यक्षतफलेक्षुभिः अलङ्कृताम् पूर्णकुम्भैः बलिभिर्धूपदीपकैः निशम्य प्रेष्टमायान्तम् वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्बो जाम्बवतीसुतः प्रहर्षवेगोच्छ्वसित शयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः ससुमङ्गलैः शङ्खतूर्यनिनादेन ब्रह्मघोषेण चादृताः प्रत्युज्जग्मुरतैर्हृष्टाः प्रणयागतसाध्वसाः वारमुख्याश्च शतशो यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भात कपोलवदनश्रियः नटनर्तकगन्धर्वाः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोकचरितानि अद्भुतानि च भगवांस्तत्र बन्धूनां पौराणाम् अनुवर्तिनां यथा विद्युपसङ्गम्य सर्वेषां मानमादधे प्रह्वाभिवादनाश्लेष करस्पर्शस्मिते क्षणैः आश्वास्य चाश्वपाकेभ्यो वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैः स्थविरैरपि आशीर्भिर्युज्यमानोऽन्यैः वन्दिभिश्चाविशत्पुरम् राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्म्याण्यारुरुहुर्विप्रा तदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ति हि दृशः श्रियो धामाङ्गमच्युतम् श्रियो निवासो यस्योरः पानपात्रं मुखं दृशाम् बाहवो लोकपालानां सारङ्गाणां पदाम्बुजम् सितातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पति पिशङ्गवासाः वनमालया बभौ घनो यतार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेहस्नुतपयोधराः हर्षविह्वलितात्मानः शिशिचुर्नेत्रजैर्जलैः अथाविशत्स्वभवनम् सर्वकाममनुत्तमम् प्रासादा यत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतम् विलोक्य सञ्जातमनो महोत्सवाः उत्तस्तुरारात् सहसासनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरे पतिम् निरुद्धम् अप्यास्रवदम्बुनेत्रयोः
विलज्जतीनां भृगुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे काविरमेत तत्पदात् चलापि यच्छ्रीर्न जहाति कर्हिचित् एवं नृपाणां क्षितिभारजन्मनाम् अक्षौहिणीभिः परिवृत्ततेजसां विधाय वैरं श्वसनो यथानलं मितो वदेनोपरतो निरायुधः स एष नरलोकेऽस्मिन् अवतीर्णस्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दामभावपिशुनामलवल्गुहास व्रीडावलोकनिहतो मदनोऽपि यासां सम्मुह्य चापम् अजहात् प्रमदोत्तमास्तां यस्येन्द्रियं विमतितुं कुहकैर्न शेकुः तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यतो बुधः एतदीशनम् ईशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैः यथा बुद्धिस्तदाश्रया तं मेनिरे बला मूढाः त्रैणं चानुव्रतं रहः अप्रमाणविदो भर्तुः ईश्वरं मतयो यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे 11 श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। अथ 12 शौनक उवाच अश्वत्थाम्नोपसृष्टेन ब्रह्मशीर्ष्णोरुतेजसा उत्तराया हतो गर्भ ईशेना जीवितः पुनः तस्य जन्म महाबुद्धेः कर्माणि च महात्मनः निधनं च यथैवासीत् सप्रेत्य गतवान् यथा तदिदं श्रोतुमिच्छामो गदितुं यदि मन्यसे ब्रूहि नः श्रद्दधानानां यस्य ज्ञानम् अदाच्छुकः। सूत उवाच अपीपलद्धर्मराजः पितृवद् रञ्जयन् प्रजाः निःस्पृहः सर्वकामेभ्यः कृष्णपादाब्जसेवया सम्पदः क्रतवो लोका महिषी भ्रातरो मही जम्बूद्वीपाधिपत्यम् च यशश्च त्रिदिवं गतम् किं ते कामा सुरस्पार्हा मुकुन्दमनसोद्विजाः अधिजह्रुर्मुदं राज्ञः क्षुधितस्य यथेतरे मातुर्गर्भगतो वीरः स तदा भृगुनन्दन ददर्श पुरुषं कञ्चित् दह्यमानोऽस्त्रतेजसाम् अङ्गुष्टमात्रममलं स्फुरत्पुरटमौलिनम् अपीच्य दर्शनं श्यामं तडिद्वाससमच्युतम् श्रीमद्दीर्घचतुर्बाहुं तप्तकाञ्चनकुण्डलं क्षतजाक्षं गदापाणिम् आत्मनः सर्वतो दिशम् परिभ्रमन्तमुल्काभां भ्रामयन्तं गदां मुहुः अस्त्रतेजस्वगदया निहारमिव गोपतिः विधमन्तं सन्निकर्षे पर्यैक्षतक इत्यसौ विधूय तदमेयात्मा भगवान् धर्मगुविभुः मिषतो 10 मासस्य तत्रैवान्तर्धदे हरिः ततः सर्वगुणोदर्के सानुकूलग्रहोदये जज्ञे वंशधरः पाण्डोः भूयः पाण्डुरिवौजसाम् तस्य प्रीतमना राजा विप्रैर्धौम्यकृपादिभिः जातकं कारयामास वाचयित्वा च मङ्गलम् हिरण्यं गां महीं ग्रामान् हस्त्यश्वान् नृपतिर्वरान् प्रादात् स्वन्नं च विप्रेभ्यः प्रजातीर्थे स तीर्थवित् तमूजुर्ब्राह्मणास्तुष्टा राजानं प्रश्रयान्वितम् एष ह्यस्मिन् प्रजातन्तौ पुरूणां पौरवर्षभां दैवेन प्रतिघातेन
शुक्ले संस्थामुपेयुषि रातो वोऽनुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान्नाम्ना विष्णुरात इति लोके बृहच्छ्रवाः भविष्यति न सन्देहो महाभागवतो महान्। युधिष्ठिर उवाच अप्येष वंश्यान् राजर्षीन् पुण्यश्लोकान् महात्मनः अनुवर्तितास्विद्यशसा साधुवादेन सत्तमाः। ब्राह्मणावूचुः पार्थ प्रजापिता साक्षात् इक्ष्वाकुरिव मानवः ब्रह्मण्यः सत्यसन्धश्च रामो दाशरथिर्यता एष दाता शरण्यश्च यथा ह्यौषी नरर्षिभिः यशो वितनिता स्वानाम् दौष्यन्तिरिव यज्वनाम् धन्विनाम् अग्रणीरेष तुल्यश्चार्जुनयोर्द्वयोः हुताश इव दुर्धर्षः समुद्र इव दुस्तरः मृगेन्द्र इव विक्रान्तो निषेव्यो हिमवानिव तितिक्षुर्वसुधेवासौ सहिष्णुः पितराविव पितामह समस्साम्ये प्रसादे गिरिशोपमः आश्रयः सर्वभूतानाम् यथा देवो रमाश्रयः सर्वसद्गुणमाहात्म्ये एष कृष्णमनुव्रतः रन्ति देवैवोदारो ययातिरिव धार्मिकः धृत्या बलिसमः कृष्णे प्रह्लाद इव सद्ग्रहः आहर्तैषोऽश्वमेधानाम् वृद्धानाम् पर्युपासकः राजर्षीणाम् जनयिता शास्ता चोत्पतगामिनाम् निग्रहीता कलेरेश भुवो धर्मस्य कारणात् तक्षकात् आत्मनो मृत्युम् द्विजपुत्रोपसर्जितात् प्रपत्स्यत उपश्रुत्य मुक्तसङ्गः पदम् हरेः जिज्ञासितात्मयाथात्म्यो मुनेर्व्याससुतादसौ हित्वेदम् नृपगङ्गायाम् यास्यति अद्धा कुतो भयम् इति राज्ञ उपादिश्य विप्रा जातककोविदाः लब्धापचितयः सर्वे प्रतिजग्मुस्वकान् गृहान् स एष लोके विख्यातः परीक्षिदिति यत्प्रभुः गर्भे दृष्टमनुध्यायन् परीक्षेत नरेष्विह स राजपुत्रो ववृधे आशु शुक्लैवोडुपः आपूर्यमाणः पितृभिः काष्ठाभिरिव सोन्वहम् यक्ष्यमाणोऽश्वमेधेन ज्ञातिद्रोहजिहासया राजालब्धधनो दध्यौ अन्यत्र करदण्डयोः तदभिप्रेतमालक्ष्य भ्रातरोच्युतचोदिताः धनम् प्रहीणमाजह्रुः उदीच्याम् दिशि भूरिशः तेन संहृतसंभारो धर्मपुत्रो युधिष्ठिरः वाजिमेधैस्त्रिभिर्भीतो यज्ञैः समयजद्धरिम् आहूतो भगवान् राज्ञा याजयित्वा द्विजैर्नृपम् उवास कतिचिन्मासान् सुहृदाम् प्रियकाम्यया ततो राज्ञाभ्यनुज्ञातः कृष्णया सह बन्धुभिः ययौ द्वारवतीम् ब्रह्मन् सार्जुनो यदुभिर्वृतः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे 12ोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। अथ 13ोऽध्यायः। सूत उवाच विदुरस्तीर्थयात्रायाम् मैत्रेयादात्मनो गतिम् ज्ञात्वा गाधास्तिनपुरम् तया वाप्त विवित्सितः यावत् कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः तम् बन्धुमागतम् दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वतः पृथा गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोः ज्ञातयः ससुता स्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्राणम् तन्वैवागतम् अभिसङ्गम्य विधिवत् परिष्वङ्गाभिवादनैः मुमुचुः प्रेम बाष्पौगम्
विरह उत्कण्ठ्यकातराः राजा तम् अर्हयाञ्चक्रे कृतासनपरिग्रहम् तम् भुक्तवन्तम् विश्रान्तम् आसीनम् सुखमासने प्रश्रयावनतो राजा प्राह तेषाम् च शृण्वताम् युधिष्ठिर उवाच अपि स्मरथ नो युष्मद् पक्षच्छाया समेधितान् विपद्गणाद्विषाग्न्यादेः मोचिता यत्समातृकाः कया वृत्त्या वर्तितम् वः चरद्भिः क्षितिमण्डलम् तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विदा भागवताः तीर्थभूता स्वयं विभो तीर्थे कुर्वन्ति तीर्थानि स्वान्तस्तेन गदाभृताम् अभिनः सुहृदस्तात् बान्धवाः कृष्णदेवताः दृष्टा श्रुता वा यदवः स्वपुर्याम् सुखमासते इत्युक्तो धर्मराजेन सर्वम् तत्समवर्णयत् यथानुभूतम् क्रमशो विना यदुकुलक्षयम् नन्वप्रियम् दुर्विषहम् नृणाम् स्वयमुपस्थितम् नावेदयत्स करुणो दुःखितान् द्रष्टुमक्षमः कञ्चित्कालम् अथावात्सीत् सत्कृतो देववत्सुकम् भ्रातुः ज्येष्ठस्य श्रेयस्कृत् सर्वेषाम् प्रीतिमावहन् अबिभ्रदर्यमादण्डम् यथावद् अघकारिषु यावद्दधारशूद्रत्वम् शापाद्वर्षशतम् यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रम् कुलन्धरम् भ्रातृभिः लोकपालाभैः मुमुदे परया श्रिया एवम् गृहेषु सक्तानाम् प्रमत्तानाम् तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रम् अभाषत राजन्निर्गम्यताम् शीघ्रम् पश्येदम् भयमागतम् प्रतिक्रियानयस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः सर्वेषाम् नः समागतः येन चैवाभिपन्नोऽयम् प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्दनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतम् वयः आत्मा च जरया ग्रस्तः परगेहमुपाससे अहो महीयसी जन्तोः जीविताशायया भवान् भीमापवर्जितम् पिण्डम् आदत्ते गृहपालवत् अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिताः हृतम् क्षेत्रम् धनम् येषाम् तद्दत्तैः असुभिः कियत् तस्यापि तव देहोऽयम् कृपणस्य जिजीविषोः परैत्यनिच्छतो जीर्णो जरया वाससीव गतस्वार्थम् इमम् देहम् विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः यस्वकात् परतो वेह जात निर्वेदात्मवान् हृदि कृत्वा हरिम् गेहात् प्रव्रजेत् स नरोत्तमः अतो दीचीम् दिशम् यातु स्वैरज्ञातगतिर्भवान् हितोर्वाक् प्रायशः कालः पुंसाम् गुणविकर्षणः एवम् राजा विदुरेणानुजेन प्रज्ञाचक्षुः बोधित आजमीडः चित्वा स्वेषु स्नेहपाशान् द्रडिम्नो निश्चक्राम भ्रातृसन्दर्शिताध्वा पतिम् प्रयान्तम् सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयम् न्यस्तदण्डप्रहर्षम् मनस्विनामिव सत्सम्प्रहारः अजातशत्रुः कृतमैत्रो हुताग्निः विप्रान्नत्वा तिलगो भूमिरुक्मैः गृहम् प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलीम् च तत्र सञ्जयम् आसीनम् पप्रच्छोद्विग्नमानसः गावल्गणे क्व नस्तातो
वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता पितृव्यः क्व गतः सुहृत् अपि मयि अकृतप्रज्ञे हतबन्धुः स भार्यया आशंसमानः शमलम् गङ्गायाम् दुःखितोपतत् पितर्युपरते पाण्डौ सर्वान् सुहृदशिशून् अरक्षताम् व्यसनतः पितृव्यौ क्व गतावितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरम् अचक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्याम् विष्टभ्यात्मानमात्मनाम् अजातशत्रुम् प्रत्यूजे प्रभोः पादौ अनुस्मरन् सञ्जय उवाच नाहं वेदव्यवसितम् पित्रोर्वः कुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अथा जगाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्थायाभिवाद्याः सानुजो अभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेद गतिम् पित्रोः भगवन् क्व गतावितः अम्बा वा हतपुत्रार्ता क्व गता च तपस्विनी कर्णधार इवापारे भगवान् पारदर्शकः अता भवाशे भगवान् नारदो मुनिसत्तमः मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् लोकाः सपालायस्ये वहन्ति बलिमीशितुः स संयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसि प्रोताः तन्त्याम् बद्धा स्वदामभिः वाक्तन्त्याम् नामभिर्बद्धा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणाम् संयोगविगमाविह इच्छया क्रीडितुः स्याताम् तथैवेषेच्छया नृणाम् यन्मन्यसे ध्रुवम् लोकम् अध्रुवम् वा न चोभयम् सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः कथम् त्वनाताः कृपणा वर्तेरंस्ते च माम् विना कालकर्म गुणाधीनो देहोऽयम् पाञ्चभौतिकः कथम् अन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपदानि चतुष्पदाम् फल्गूनि तत्र महताम् जीवो जीवस्य जीवनम् तदिदम् भगवान् राजन् एक आत्मात्मनाम् स्वदृक् अन्तरोऽनन्तरो भाति पश्यतम् माययोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् अभावाय सुरद्विषाम् निष्पादितम् देवकृत्यम् अवशेषम् प्रतीक्षते तावद्यूयम् अवेक्षध्वम् भवेद्यावदिहेश्वरः धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत ऋषीणाम् आश्रमम् गतः स्रोतोभिः सप्तभिर्या वै स्वर्धुनी सप्तधा व्यधात् सप्तानाम् प्रीतये नाना सप्तस्रोतः प्रचक्षते स्नात्वानुसवनम् तस्मिन् हुत्वा चाग्नीन् यथाविधि अभ्भक्ष उपशान्तात्मा सास्ते विगतैषणः जितासनो जितश्वासः प्रत्याहृतषडिन्द्रियः हरिभावनया ध्वस्त रजः सत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे ध्वस्तमायागुणोदर्को निरुद्धकरणाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मैवाबुः सन्न्यस्ताखिलकर्मणः सवाद्यतनाद्राजन् परतः पञ्चमेहनीम् कलेवरम् हास्यति स्वम् तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे पत्युः पत्नी सहोटजे बहिस्थिता पतिम् साध्वी
तमग्निम् अनुवेक्ष्यति विदुरस्तु तदाश्चर्यम् निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्मात् गन्तातीर्थनिषेवकः इत्युक्त्वा धारुहत्स्वर्गम् नारदः सहतुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहात्शुचः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे 13 श्रीहरये नमः। श्रीहरये नमः।